सर्वरूपे च नमः कल्याणदायिके। महासम्पत्प्रदे देवी धनदायै नमोऽस्तु ते। महाभोगप्रदे देवी महाकामप्रपूरिते। सुखमोक्षप्रदे देवी धनदायै नमोऽस्तु ते। ब्रह्मरूपे सदानन्दे सदानन्दस्वरूपिणी द्रुतसिद्धिप्रदे देवी धनदायै नमोऽस्तु ते। उद्यत्सूर्यप्रकाशाभे उद्यदादित्यमण्डले शिवतत्त्वप्रदे देवी धनदायै नमोऽस्तु ते। विष्णुरूपे विष्णुनुते विश्वपालनकारिणी महासत्त्वगुणे कान्ते धनदायै नमोऽस्तु ते। शिवरूपे शिवानन्दे कारणानन्दविग्रहे विश्वसंहाररूपे च धनदायै नमोऽस्तु ते। पञ्चतत्त्वस्वरूपे च पञ्चाचार सदारते साधकाभीष्टदे देवी धनदायै नमोऽस्तु ते। सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री श्रीशाङ्घ्रिभक्तिं हरदासदास्यं प्रसन्नमन्त्रार्ध दृढैकनिष्ठा गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं पदं श्रीः। पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगान् प्रदेहि मे देहि पुनः पुनस्त्यं। वागार्धसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्मनि। एकभुक्तोऽन्वहमेकवर्षं विशुद्धति सप्तति वारजापि अमन्दसौभाग्य परमाकटाक्षात् भवेत् सहस्राक्ष शताधिक श्रीः भवेत् सहस्राक्ष शताधिक श्रीः। नमः सर्वरूपे च नमः कल्याणदायिके। महासम्पत्प्रदे देवी धनदायै नमोऽस्तु ते। महाभोगप्रदे देवी महाकामप्रपूरिते। सुखमोक्षप्रदे देवी धनदायै नमोऽस्तु ते। ब्रह्मरूपे सदानन्दे सदानन्दस्वरूपिणी द्रुतसिद्धिप्रदे देवी धनदायै नमोऽस्तु ते। उद्यत्सूर्यप्रकाशाभे उद्यदादित्यमण्डले शिवतत्त्वप्रदे देवी धनदायै। नमोऽस्तु ते। विष्णुरूपे विष्णुनुते विश्वपालनकारिणि महासत्त्वगुणिकान्ते धनदाये नमोऽस्तु ते। शिवरूपे शिवानन्दे कारणानन्दविग्रहे विश्वसंहाररूपे च धनदाये नमोऽस्तु ते। पञ्चतत्त्वस्वरूपे च पञ्चाचार सदारते साधकाभीष्टदे देवी धनदायै नमोऽस्तु ते। सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री श्रीशाङ्घ्रिभक्तिं हरदासदास्यं प्रसन्नमन्त्रार्ध दृढैकनिष्ठा गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं पदं श्रीः। पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगान् प्रदेहि मे देहि पुनः पुनस्त्यं वागार्धसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगम् पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्मनि। एकभुक्तोऽन्वहमेकवर्षं विशुद्धति सप्तति वारजापि अमन्दसौभाग्य परमाकटाक्षात् भवेत् सहस्राक्ष शताधिक श्रीः भवेत् सहस्राक्ष शताधिक श्रीः। नमः सर्वरूपे च नमः कल्याणदायिके महासम्पत्प्रदे देवी धनदायै नमोऽस्तु ते। महाभोगप्रदे देवी महाकामप्रपूरिते सुखमोक्षप्रदे देवी धनदायै नमोऽस्तु ते। ब्रह्मरूपे सदानन्दे सदानन्दस्वरूपिणी द्रुतसिद्धिप्रदे देवी धनदायै नमोऽस्तु ते। उद्यत्सूर्यप्रकाशाभे उद्यदादित्यमण्डले शिवतत्त्वप्रदे देवी धनदायै नमोऽस्तु ते। विष्णुरूपे विष्णुनुते विश्वपालनकारिणि महासत्त्वगुणिकान्ते धनदायै नमोऽस्तु ते। शिवरूपे शिवानन्दे कारणानन्दविग्रहे विश्वसंहाररूपे च धनदायै नमोऽस्तु ते। पञ्चतत्त्वस्वरूपे च पञ्चाचार सदारते साधकाभीष्टदे देवी धनदायै नमोऽस्तु ते। सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री। विभूतिवृद्धिं कुरु मे गृहे श्री। सौभाग्यवृद्धिं कुरु मे गृहे श्री। श्रीशाङ्घ्रिभक्तिं हरदासदास्यं प्रसन्नमन्त्रार्ध दृढैकनिष्ठा। गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं पदं श्रीः। पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगान् प्रदेहि मे देहि पुनः पुनस्त्यं। वागार्धसिद्धिं बहुलोकवश्यं मयस्थिरत्वं ललनासुभोगम् पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्मनि। य एकभुक्तोऽन्वहमेकवर्षं विशुद्धति सप्तति वारजापि। अमन्दसौभाग्य परमाकटाक्षा भवेत् सहस्राक्ष शताधिक श्रीः। भवेत् सहस्राक्ष शताधिक श्रीः।